अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ वार्ताः। हाथरस दुर्घटनायाः मुख्यः आरोपी मधुकर देवप्रकाशः उत्तरप्रदेशारक्षिबलेन निगडितः। एकविंशत्युत्तरैकशत जनानां मृत्योः अनन्तरं पलायितः आसीत् 1 लक्ष रूप्यकाणां राशिप्रदान घोषितः मधुकरः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः चतुर्दिनात्मिकीं यात्रामुद्दिश्य अद्य ओडिशा राज्यं गच्छति। भुवनेश्वरस्थले गोपबन्धुदासवर्यस्य 96तम पुण्यतिथिम् उपलक्ष्य आयोजयिष्यमाणे कार्यक्रमे सम्मिलिता भविष्यति राष्ट्रपतिः। गुजरात राज्ये प्रचंड वृष्टिपातमालक्ष्य संचेतना प्रवर्तमाना। उत्तर दक्षिणवर्ति गुजराते नारंगवर्णीया अथ मध्य गुजराते सौराष्ट्रे च वृष्टेः पीतवर्णीया संचेतना प्रकाशितं गता। तावत् राजस्थानस्य अनेकेषु स्थलेषु महद्वृष्टिपातेन मार्गेषु जलाधिक्यं दृष्टिं गतम्। भारतीय क्रिकेट दलस्य जिम्बाब्वे यात्रायाः अद्य प्रभृति प्रारम्भः। हरारे क्रीडाङ्गणे भविष्यति पञ्चस्पर्धायुतायाः 20-प्रतिविंशति श्रृङ्खलायाः प्रथमा क्रीडा। शुभमन गिल इत्येतस्य नायकत्वे युवा भारतीयं दलं जयेन समं कर्तुं प्रयतिष्यते। स्पर्धायाः समारम्भम्। यूरो कप इति प्रतियोगितायाः रोमाञ्चके द्वन्द्वे फ्रांस दलेन पुर्तगाल दलं पेनल्टी शूट आउट इति चक्रे पराजित्य उपान्त्यचक्रे स्थानं सुनिश्चितम्। तत्रैव अतिरिक्तकाले संजातेन गोलकसाहाय्येन जर्मनी दलं पराभूय स्पेन दलं अन्तिमचतुर्थे समूहे प्रविष्टवत्। वार्ताः विस्तरेण। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः चतुर्दिनात्मिकीं यात्राम् उद्दिश्य अद्य ओडिशा राज्यं गच्छति। तत्र भुवनेश्वरस्थले आयोजयिष्यमाणे उत्कलमणि पण्डित गोपबन्धुदासवर्यस्य 96तम पुण्यतिथौ राष्ट्रपतिः सम्मिलिता भविष्यति। सममेव रविवासरे अर्थात् श्वः राष्ट्रपतिवर्या पुरी स्थितां भगवतः जगन्नाथस्य गुण्डिचा यात्राम् अवलोकयिष्यति। निजयात्रावधौ राष्ट्रपतिः उदयगिरि स्थितानां सुरङ्गाणां निरीक्षणमपि करिष्यति। अत्रान्तरे राष्ट्रपतिः द्रौपदी मुर्मुः विभूति कानूनगो कॉलेज ऑफ आर्ट एंड क्राफ्ट्स इत्येतस्य अथ उत्कल यूनिवर्सिटी ऑफ कल्चर इत्येतस्य छात्रैः समं संवादमपि करिष्यति। प्रधानमन्त्री नरेन्द्र मोदी जुलाई मासस्य 8 दिनाङ्कम् आरभ्य 10 दिनाङ्कं यावत् रूस ऑस्ट्रेलिया इत्यनयोः आधिकारिकयात्रायै गमिष्यति। आद्यद्वये दिवसे रूस देशस्य द्विदिवसीय यात्राकाले प्रधानमन्त्री भारत-रूस वार्षिक शिखर सम्मेलने सम्मिलितः स्यात्। एतत्काले उभयोः देशयोः मध्ये बहुआयामि सम्बन्धेषु विस्तृत समीक्षायाः सम्भावना अस्ति। तत्रैव रूस देशस्य पश्चात् प्रधानमन्त्री मोदी ऑस्ट्रेलिया देशं गमिष्यति। 41 वर्षेषु कस्यापि भारतीय प्रधानमन्त्रिणः इयं प्रथमा ऑस्ट्रेलिया यात्रा राजकीय सम्बन्धानां दृष्ट्या महती स्यादिति अनुमितिः क्रियते। उपराष्ट्रपतिः जगदीप धनखडवर्यः द्विदिनात्मकयात्राम् उद्दिश्य अद्य केरलराज्यं गच्छति। निजयात्रायाः प्रथमे दिने अर्थात् अद्य उपराष्ट्रपतिः भारतीयान्तरिक्षविज्ञानप्रौद्योगिकी संस्थानस्य 12 दीक्षान्तसमारोहे मुख्यातिथित्वेन सम्मिलितः स्यात्। अत्रान्तरे उपराष्ट्रपतिः मेधाविछात्रेभ्यः संस्थानस्य उत्कृष्टतापदकानि अपि प्रदास्यति। तत्रैव श्वः अर्थात् जुलाई मासस्य 7मे दिनाङ्के उपराष्ट्रपतेः कोल्लम अष्टमुडी बैक वाटर इत्येतत्र यात्रायाः कार्यक्रमः अपि अस्ति। भारतीय जनसंघस्य संस्थापकस्य शिक्षाविदः प्रखरवक्तुः विस्तृतव्यक्तित्वस्य धने डॉक्टर श्यामा प्रसाद मुखर्जिनः अद्य जन्मदिवसः अस्ति। तस्य जन्म अद्यतनदिवसे 1929तमाब्दे अभवत्। राष्ट्रीय स्वयंसेवक संघस्य सरसंघ संचालक गुरु गोलवलकरतः परामर्शम् आदाय एव तेन राष्ट्रीय जनसंघस्य स्थापना कृता आसीत्। संसदि सः स्ववक्तव्येषु 77-300 अनुच्छेदं समापयितुं बलं दत्तवान्।
सः स्वसङ्कल्पं पूरणाय विना अनुमितमेव जम्मूकश्मीरं गतवान्। तत्रैव सद्यः एव निगडितस्य तस्य कारागारे एव मृत्युः अभवत्। श्यामाप्रसाद मुखर्जी स्वकीयं समस्तं जीवनं राष्ट्राय समर्पितवान् आसीत्। तस्य दृष्टिरेव अद्य कोटिशः जनेभ्यः प्रेरणां ददाति। एतदवसरे देशस्य विभिन्नभागेषु कार्यक्रमाः आयोज्यन्ते। भारतीय जनता पार्टीति दलस्य राष्ट्रीयाध्यक्षः जगत्प्रकाश नड्डाः अद्य श्रद्धेयस्य डॉक्टर श्यामाप्रसाद मुखर्जी इत्येतस्य जयन्त्यवसरे तस्मै पुष्पाञ्जलिम् अर्पयिष्यति। तत्रैव सः जेपी नड्डाः जम्मूकश्मीरे विस्तारितकार्यसमितेः मन्त्रणामपि सम्बोधयिष्यति। राष्ट्रीय स्वयंसेवक संघस्य प्रतिवर्षम् आयोज्यमानम् अखिल भारतीय स्तरस्य प्रान्तप्रचारकोपवेशनम् एतद्वर्षे जुलै मासस्य 12, 13, 14 दिनाङ्कपर्यन्तं झारखण्डस्य राजधान्यां रांची प्रान्ते स्युः। मे-जून मासयोः सम्पन्नस्य संघस्य प्रशिक्षणवर्गाणां प्रायः मासद्वयस्य शृङ्खलायाः पश्चात् देशस्य समस्त प्रान्तप्रचारकाः एतस्मिन् उपवेशने उपस्थिताः भविष्यन्ति। संघस्य संघटनयोजनायाम् आहत्य 46 प्रान्तानि सन्ति। अखिल भारतीय प्रचार प्रमुखः सुनील आम्बेकरः उक्तवान् यत् उपवेशने संघस्य प्रशिक्षणवर्गस्य वृत्तान्तसमीक्षयोः आगामि वर्षस्य योजनायाः क्रियान्वयने सरसंघचालकस्य वर्षस्य 24-25-शतोत्तर-2000 प्रवासयोजना सदृशविषयेषु अपि चर्चा स्युः। क्रीडावार्तायां भारतीय क्रिकेट दलस्य जिम्बाब्वे यात्रायाः अद्य प्रभृति प्रारम्भः भवति। हरारे क्रीडाङ्गणे 5 स्पर्धायुतायाः 20-20 श्रृङ्खलायाः प्रथमा क्रीडा भविष्यति। शुभमन गिल इत्येतस्य नायकत्वे युवा भारतीयं दलं जयेन समं स्पर्धायाः समारम्भार्थं प्रयतिष्यते। तृतीयवरीयतां प्राप्तस्य स्पेन् दलस्य कार्लोस अल्कराज इत्यसौ विम्बल्डन् इत्येतस्मिन् पुरुषैकलस्य चतुर्थचरणे स्थानं प्राप्तवान्। तृतीयचरणस्य द्वन्द्वे अल्कराज इत्यसौ अमेरिका दलस्य फ्रांसिस टियाफो इत्यमुं पञ्चकद्वन्द्वे पराजये सफलतां लब्धवान्। कार्लोस इत्यसौ एतद्वन्द्वं 5-7-6-2, 4-6-7-6-6-2 अन्तरालेन विजितवान्। प्रियाः वार्तावली वीक्षकाः, वार्तावली इत्येतस्य कार्यक्रमस्य नवीनाङ्कस्य प्रसारणम् अद्य सायं 6:30 भविष्यति। तस्यैव च पुनः प्रसारणं श्वः प्रातः 7:30 भवन्तः द्रष्टुं शक्नुवन्ति। तस्य तद्धारणं वृथा। अष्टादश्यां लोकसभायां तु एतस्मिन् पर्याये संस्कृतभाषया शपथः स्वीकर्तारः 22 संख्याकाः सांसदाः सन्ति। अगर मुझे पूर्ण होना है, अगर मुझे भारत की संस्कृति जाननी है, अपने आप को जानना है, तो मुझे संस्कृत अवश्य ही पढ़नी पड़ेगी। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।